हरि ओम हिरण्यवर्णाम हरिणीं सुवर्ण रतस्त्रजाम चंद्राम हिरण्मयीं लक्ष्मीं जातवेदो महावह ताम आवह जातवेदो लक्ष्मीं मनपगामिनीं यस्याम हिरण्यं विन्देयं गामश्वं पुरुषाणहं अश्वपूर्वाम रथ मध्यां हस्तिरात्रबोधिनीं श्रियां देवी मुखहवये शीर्मा देवी जुषताम कांसोऽस्मिताम् हिरण्यप्राकाराम् आर्द्रां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मस्थितां पद्मवर्णां तामिहो भवये श्रियं चन्दा प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदाराम् तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथविलवः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्य अलक्ष्मीः उपेतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं दधातु मे शुक्तिपासा बलां ज्येष्ठाम् अलक्ष्मीम् नाशयाम्यहम् अभूतिम् समृद्धिम् च सर्वाद् निर्णुज्ञे गृहात् गन्धद्वाराम् द्वराधर्षाम् नित्यपुष्टाम् करिषिणीम् ईश्वरीम् सर्वभूतानाम् तामिह भवये श्रियम् मनसः काममाहूतिम् वाचः सत्यमशिमहि पशूनाम् रूपमन्यस्य मयि श्रीशयताम् यशः कर्मेण सजाभूता मयि सम्भव कर्म श्रियम् वासय मे कुले मातरम् पद्ममालिनीम् आपः स्रजन्तु स्निग्धानि चिक्लित वसमे गृहे नीच देवीम् मातरम् श्रियम् वासे मे कुले आद्राम् यः कर्णीम् यष्टिम् सुवर्णाम् हेममालिनीम् सूर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावः आद्राम् पुष्करणीम् पुष्टिम् पिङ्गलाम् पद्ममालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावः ताम् महावः जातवेदो लक्ष्मीम् मर्पकामिनीम् यस्याम् हिरण्यम् प्रभूतम् गावो दास्योऽश्वान् विन्देयम् पुरुषाणहम् यः शुचि प्रजतो भूत्वा जूयादाचमन्वहम् सूक्तम् पचदशम् श्रीः कामः सततम् जपेत् पद्मानने पद्मगुरु पद्माक्षि पद्मसम्भवे तन्मे भजसि पद्माक्षि येन सौख्यम् लभाम्यहम् अश्वदायै गोदायै धनदायै महाधने धर्मे लभताम् देवि सर्वकामाश्च देहि मे पद्मानने पद्मवित् पद्मपत्रे पद्मप्रिये पद्मदलाय ताक्षि विश्वप्रिये विष्णुमनोनुकूले त्वत्पाद पद्ममयि सन्निधत्स्व पूतम् पौतम् धनम् धान्यम् हस्तेष्वादि गवेरथम् प्रजानाम् भवसि माता आयुष्मतम् तु करोतु मे धनम् अग्निर्धनम् वायोर्धनम् सूर्यो धनम् वसुः धनम् इन्द्रो बृहस्पतिर्वरुणम् धनम् अस्तु मे वैनतेय सोमम् पिबम् सोमम् पिबतु वृत्रः सोमम् धनस्य सोमिनो मह्यम् दधातु सोमिनः न क्रोधो न च मात्सर्यम् न लोभो न शुभामतिः भवन्ति कृतपुण्याणाम् भक्तानाम् श्रीसूक्तम् जपेत् सरसिज निलिये सरोज हस्ते धवल तारांशुक ग्रंथ माल्य शोभे भगवती हरि वल्लभे मरोते त्रिभुवन भुति करि प्रसीद मह्यम् विष्णुपत्नीम् क्षमाम् देवीम् माधवीम् माधव प्रियाम् लक्ष्मीम् प्रिय सखीम् देवी नमाम्यच्युतवल्लभाम् महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् श्रीवर्चस्वम् आयुष्टम् आरोग्यम् आविधात् शोभमानम् महीयते धान्यम् धनम् पशुम् बहुपुत्र लाभम् शतसंवत्सरम् दीर्घम् आयुः इति श्रीसूक्तम्।